हरिः ॐ। श्रीमहाविष्णुनारायणसहस्रनामस्तोत्रम्। श्रीमन्नारायणो विष्णुः वासुदेवः सुदर्शनः। शङ्खचक्रगदापाणिः वज्रकिरीटधारणः। सुदर्शनचक्रहस्तो पाञ्चजन्यशङ्खधरः। कौमोदकी गदापाणिः शार्ङ्गधनुर्विराजितः। नन्दकखड्गभ्राजिष्णुः वनमालाविभूषितः। कौस्तुभोद्भासितोरस्को विलसत्कर्णकुण्डलः। नीलमेघसमाकारः पीताम्बरसुशोभितः। कोटिसूर्यप्रभाभासो नानालङ्कारभूषितः। प्रसन्नास्यो लोहिताक्षो भक्ताभयप्रदायकः। कल्याणगुणसम्पूर्णो दिव्यमङ्गलविग्रहः। वैकुण्ठनगराधीशः क्षीरसागरसेवितः। अनन्तो गरुडारूढः आदिशेषसमर्चितः। समस्तजगन्निवासः कौस्तुभमणिभूषणः। जीवात्मकश्चित्प्रकाशो देवताप्रियभाषणः। सदाचारः सदा पूर्णः सङ्कर्षणः सनातनः। दामोदरो हृषीकेशो दमनो विश्वहर्षणः। श्रीवासुदेवः प्रद्युम्नो अनिरुद्धो जनार्दनः। उपेन्द्रो हरिर्विरामो माधवः केशवोच्युतः। श्रीवराहोधरानाथः श्रीधरः पुरुषोत्तमः। नारसिंहस्त्रिलोकेशो वामनो बलिमर्दनः। अधोक्षजो दिव्यतेजाः पद्मनाभस्त्रिविक्रमः। भृगुरामो रामचन्द्रः कृष्णो देवकीनन्दनः। श्रीचक्रपद्मासनस्थः श्रीदेवी सेवितः सदा। विश्वधारको विरजो नानाज्वालाविराजितः। मूलाधारचक्रस्थितः सीतालक्ष्मणसेवितः। आञ्जनेयार्चितः स्वामी राजा रामः सुधाकरः। स्वाधिष्ठानचक्रस्थितः जीवारोग्यविवर्धनः। प्राणशक्तिप्रदो वैद्यः धन्वन्तरिः सुधानिधिः। मणिपूरकचक्रस्थः सत्यभामासमर्चितः। रुक्मिणीसेवितः शौरी कृष्णमूर्तिः सुरेश्वरः। अनाहतचक्रस्थितः श्रीभूदेवी समाश्रितः। वराहसहितो योगी नारसिंहः सुरारिः। विशुद्धिचक्रान्तरस्थः पद्मावती समन्वितः। वकुलार्चितो गोविन्दः श्रीनिवासः सुखप्रदः। आज्ञाचक्रान्तरस्थितः सप्ताश्वरथसारथिः। ज्योतिर्मण्डलसञ्चारी दिवाकरः सुलोचनः। सप्तचक्रान्तरस्थितः वरुणाग्निसमन्वितः। वायुराकाशसंयुक्तः दशेन्द्रियविभूषितः। सहस्रान्तरस्थितः सहस्रादित्यशोभितः। सहस्रकमलानन्दः सहस्रमुखभासितः। हृदयपद्मासनस्थो महालक्ष्मीसमन्वितः। अष्टदिक्पालसंयुक्तो नारदमुनिसंस्तुतः। मनोबुद्ध्यहङ्कारादिः पञ्चभूतसमावृतः। शब्दस्पर्शरसानन्दी सर्वेन्द्रियसञ्चालकः। निराकारो निर्विकारो निरवध्यो निरामयः। निर्विकल्पो निष्कळङ्को नित्यशुद्धो निरञ्जनः। निराभासो निरासक्तो निष्पापो निरुपद्रवः। निराकाशो निराधारो नित्यतृप्तो निराश्रयः। वेदकर्ता वेदकीर्तिः वेदनेता वेदगतिः। वेदभर्ता वेदमूर्तिः वेदशास्ता वेदपतिः। वेदस्रष्टा वेदद्रष्टा वेदनादो वेदविधिः। वेदगात्रो वेदमन्त्रः वेदधामो वेदक्रमः। दीनबन्धुर्लोकनाथो देवदेवो जगत्पतिः। मृत्युहर्ता प्राणदाता जीवमित्रो दयानिधिः।
जीवकर्ता जीवभर्ता जीवनेता जीवगतिः जीवत्राता जीवभ्राता जीवशास्ता जीवपतिः मृत्युरूपो महातेजा सोमकासुरभञ्जनः वेदोद्धर्ता वेदधाता वेदमन्त्रार्थबोधकः कूर्मरूपो महाकायो मन्दराचलचालकः श्रीवैष्णवी वेषधारी सुधारसप्रदायकः प्रोढरूपो महाकारो भूदेवी देहधारकः हिरण्यासुरसंहर्ता सत्यधर्मप्रतिष्ठितः विपादयाप्तलोकेशः इन्द्रादिदेवतार्चितः बलिदानवसंहारी त्रिगुणातीतस्थावरः सिंहो हंसो नारसिंहः स्तम्भोद्भवस्वयंभुवः परात्परः परन्धामः सुन्दर इन्दिरेश्वरः दानवान्तको देवेशः प्रह्लादभक्तपालकः जगन्नुत मृगाकारो ज्वलितानलवीक्षणः हरीश्वरो नराकारो दंष्ट्रानलभयङ्करः अरुणकान्तिसंयुक्तः करुणावरुणालयः ब्रह्मादिदेवताराध्यो नारदार्चितविग्रहः रमासंस्थितवामाङ्कः चराचरविराजितः विश्वरूपो विशालाक्षः फालनेत्रानलोज्ज्वलः निग्रहानुग्रहासक्तः उग्रभासुरविग्रहः सदा शान्तसमायुक्तो भक्तलोकसमन्वितः साकारो वीरगम्भीरः सुरासुरनरेश्वरः विश्ववन्दितो विश्वेशो विरक्तो भक्तपूजितः सर्वजगज्जनानन्दो ज्ञानभक्तभयापः विप्रपूज्यो विप्रसेव्यो विप्रवर्यो विप्रेश्वरः विप्रहितो विप्रानन्दो विप्रेन्द्रो विप्रवन्दितः।